नवरात्रि नवरात्रिन्नां दिवसं भावं ध्यानं चन्द्रार्थकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गात्रिनेत्रां पठां परपरिदानं रत्नकिरीडनामलङ्कारभूषिता प्रफुल्लवन्दना पल्लवाधारं कान्तकपोलां तुकं कुजां कमनीयां लावण्यां स्नेमुखीं क्षीणमध्यां निदम्बिनीं स्तुति या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मा शैलपुत्रिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मा शैलपुत्रिरूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमस्तस्ये नमो नमः स्तोत्रं प्रथमं दुर्गा त्वं हि भवसागरतारिणि धन ऐश्वर्यदायिनि शैलपुत्री प्रणमाम्यहं त्रिलोकजननीं त्वं हि परमानन्दप्रदायिनि सौभाग्यारोग्यदायिनि शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनि मुक्तिमुक्तिदायिनि शैलपुत्री प्रणमाम्यहम् कवचम् ओङ्कार मे शिरप्पातु मूलाधारनिवासिनि ह्रींकार पातुललाढे महेश्वरी श्रृङ्कार पादुवतने महेश्वरी। हुङ्कार पादुहृदयं तारिणी शक्तिस्वकृता फट्कार पादु सर्वाङ्के सर्वसिद्धिफलप्रदे ॐ देवि शैलपुत्र या नमः ओ